संयोगम् लभते पौर्वदेहिकम् यतते च ततो भूयः संसिद्धौ कुरुनन्दना तत्र तम् बुद्धिसंयोगम् लभते पौर्वदेहिकं यतते च ततः भूयः संसिद्धौ कुरु नन्दना तत्र तं बुद्धिसंयोगम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकम् लभते पौर्वदेहिकम् यतते च ततो भूयः यतते च ततो भूयः संसिद्धौ कुरुनन्दना संसिद्धौ कुरुनन्दना तत्र तं बुद्धिसंयोगल्लभते पौर्वदेहिकम् तत्र तं बुद्धिसंयोग लभते पौर्वदेहिकम् यतते च ततो भूयः संसिद्धौ यत कुरुनन्दना यतते च ततो भूयः संसिद्धौ कुरुनन्दना तत्र तं बुद्धिसंयोगल्लभते पौर्वदेहिकम् यतते च ततो भूयः संसिद्धौ कुरुनन्दना तत्र तं बुद्धिसंयोगं लभते पार्वदेहिकं यतते च नतो भूयः संसिद्धौ कुरु